ईष्टबलप्रदां हरिहर ब्रह्मादिविसेवितां युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते नवदनाशुगन्धाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीदमर्क्यं प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विबोधं सर्वन्नमः विवरणाद्विगां वाचं पद्मालयां पद्मां शुचिं स्वाहां सुधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यमुक्तां विभावरे अतिदित्यदित्यं वसुधां वसुधारिणीं नमामि कमलाकान्तां क्षमां क्षीरोदसम्भवां अनुग्रहवरां बुद्धिमनघां हरिवल्लभां अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मात्मवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चन्द्रभुजां चन्द्ररूपां इन्दिरां सीतरां आज्ञाधरणीं बुद्धिं शिवां शिवकरीं सतीं विमलां विश्वधरणीं दुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करणीं शान्तां शुक्लमाल्यां परां श्रियं भास्करीं बिल्वलयां परारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्यां शुभप्रदां भवेश्वरदानन्दां वरलक्ष्मीं वसुप्रदां शुभामलिन्यप्राकारां सुन्दरतनयां दियां नमामि मङ्गलां देवीं विष्णुभक्तस्थलस्थितां विष्णुभक्ते प्रसन्नाक्षीं नारायणसमास्थितां दारिद्र्यध्वंसिनीं देवीं सर्वभद्रभवारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं ॐ मेलं गट्टि मेलं ॐ लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गरामेश्वरीं कादेवोदरमन्दरे कमलितां लोकैकदीपां दुरां श्रीरङ्गनाक्षरत्रैववत्रमेन्द्रगङ्गाधरां स्वान्त्रैलोक्यप्रियं शरण्यां वन्दे मुकुन्दप्रियां जय बोल महालक्ष्मी माता की जय श्री राम अय्या नमस्कार చేసుకొని చెప్పండి అన్నయ్య आवाहित आवाहित मांगल्य मांगल्य देवताः देवताः सुप्रीतः सुप्रीतः सुप्रसन्नः सुप्रसन्नः वरद वरद भवन्तु भवन्तु सुप्रीतः सुप्रसन्नः वरद भवन्तु महालक्ष्मी अनुग्रह कृपा कटाक्ष बल सिद्धिरस्तु अस्तु सौमंगल्याभिवृद्धिरस्तु कीर्तन